स्वस्ति न इंद्र वृद्धसर्वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु बृहदस्वामनुतः कृष्णिमातरः सौभाग्यवानो विदधते सुजन्मयः अग्निर्देवामनवः सूर्यचक्षुषो विश्वेनो देवा अवसागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येतामाक्षभिर्यजत्रः स्थिरैरङ्गैः सुष्ठुवाङ्गं सस्तनुभिर्वसेमहि देवहितं यदायुः शतमिनो शरदोयन्ति देवा यत्र नश्चक्रः जरिसन्तनो नाम पुत्रासो यत्र पितरोर्भवन्ति मानो मध्य एडिकितार्यगन्तुः आदित्यो आदित्य अन्तरिक्षमदिति माता स पिता स पुत्रः विश्वे देवः अदिति पञ्चजना अदितिजातम् अदितियुनक्तं माम् ॐ द्यौः शान्ति अन्तरिक्ष शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिः हरि ओम शान्तिः शान्तिः शान्तिः। बोलो सच्चिदानंद भगवान की जय। आनंद कंद सच्चिदानंद भगवान की जय। श्री परम पूरी भगवान की जय। अभी हम लोग भजनों के माध्यम से हमारे